तन्मय मनः शिवसंकल्पमस्तु। गोपालपुरोहितः देवान् पुष्पाक्षतं समर्पितवान्। ब्राह्ममुहूर्ते सः प्रतिदिनं यथासाङ्गम् अर्चनं करोति स्म। अद्यापि यथा नित्यं गर्भगृहे पूजनोत्तरं नेत्रे निमील्य सः उपाविशत्। समाप्ते ध्याने सति गोपालमहोदयः गर्भगृहात् बहिः आगच्छत्। पद्मे, त्वं कदा आगतवती? अत्र किं करोषि? तात, अहं तु प्रतिदिनम् उषःकाले आगच्छामि। भवान् देवपूजने तल्लीनः। मया पुष्पमाला निर्मिता, तत्सहितं भवता गीतानि सूक्तानि अपि श्रुतानि। भवान् श्रेष्ठः भक्तः खलु। एतादृशं यथासाङ्गं पूजनं न कोऽपि कर्तुं शक्नोति। एवं मा वद पद्मे, वयं तु कः पदार्थः खलु। सर्वशक्तिमान् परमेश्वरः स्वयमेव अर्चनं कारयति। स एव कर्ता, स एव कारकः। अस्तु, इदानीं गृहं गच्छावः। गाणगापुरे एकस्मिन् प्रासादे गोपालमहोदयः सपरिवारं निवसति स्म। तस्य दिनचर्या उषःकाले 4 आरभते स्म। योगासनानि तथा सूर्यनमस्कारान् समाप्य सः मन्दिरम् आगच्छति स्म। मन्दिरस्य गर्भगृहे पूजनं करोति स्म। तस्य दुहिता पद्मजा तम् अनुगच्छति स्म। विविधानि सूक्तानि, विविधाः प्रार्थनाः वेदशास्त्रसम्पन्नस्य गोपालपुरोहितस्य मुखोद्गतानि आसीत्। शुद्धं, स्पष्टं तथा च अस्खलितम् उच्चारणम् इति तस्य गायनस्य वैशिष्ट्यम् आसीत्। तेन गीतानि सूक्तानि पद्मजा लक्ष्यपूर्वकं शृणोति स्म। सा अपि विविधाः प्रार्थनाः गायति स्म। पिताश्री एव सर्वश्रेष्ठपूजकः इति सा मन्यते स्म। तौ गृहं प्रत्यागच्छताम्। अद्य सर्वेषां कृते महत्त्वपूर्णः दिवसः आसीत्। महानसे माता नैकानि मिष्टान्नानि कृतवती। पद्मायाः भगिन्यौ अखिलं प्रासादं सुशोभितं कृतवत्यौ, तथा च बन्धू प्रासादं स्वच्छीकृतवन्तौ। पद्मा तस्याः कक्षे नूतनां शाटिकां पर्यदधात्। तस्याः अग्रजा केशान् सुगन्धितया पुष्पमालया शोभितवती। 11 अतिथयः आगच्छन्। पद्मायाः पितरौ तेषां स्वागतं कृतवन्तौ। ते प्रधानप्रकोष्ठे न्यषिदन्। पितुलानि सर्वेषां कृते पृथुकान्, पर्पटान् तथा च मिष्टान्नानि पर्यवेशय। क्षणदशकोत्तरं पद्मा प्रधानप्रकोष्ठे आगत्य निर्दिष्टासने उपाविशत्। तव नाम किं? सम्प्रति किं करोषि? वकीलमहोदया पृष्टवती। मम नाम पद्मजा। अहं वैदिकगणितस्य अध्ययनं करोमि। साधु, वित्तव्यवस्थापने अपि कुशला असि किल? आम्, पिताश्री एव मम गुरुवर्यः। सः बाल्यात् प्रभृति मां सर्वान् विषयान् पाठयति, मां दिग्दर्शनं करोति। पद्मा सात्मविश्वासं ब्रुवन्ती आसीत्। तस्याः भाषणेन अतिथयः अस्मयन्। अतिथिषु युवकस्य पिता श्रीमार्तण्डमहोदयः तौ पार्श्वाङ्गणे अप्रेषयत्। तौ दोलायाम् उपविष्टवन्तौ। भवती शोभना अस्ति। धन्यवादाः। अहं कीदृशा इति मन्यते भवती? भवान् अपि शोभनः अस्ति। मया किञ्चित् महत्त्वपूर्णं वक्तव्यम्। अहं प्रयत्नशीलः व्यावसायिकः अस्मि। सम्प्रति मम व्यवसाये उन्नति अथवा अवनति न केवलं वाणिज्ये, तत्सहितं जीवने अपि विद्यते। तत्र मनसः सन्तुलनं कुर्मः चेत् सर्वं शुभमेव भवति, नात्र संशयः। तथापि पुनरेकवारं मन्त्रयताम्, निर्धनेन सह जीवितं जटिलं कष्टकारकं च भवति। भवता श्रुतं वा? वैवाहिकजीवने स्त्री पुरुषस्य अर्धाङ्गिनी भूत्वा दुःखानि न्यूनीकरोति, सुखानि द्विगुणयति। एतादृशी अर्धाङ्गिनी अहं भविष्यामि। भवतः अनुमतिः अस्ति चेत् अयं विवाहः भविष्यति।
तौ प्रधानप्रकोष्ठे प्रत्यागच्छताम्। पद्मायाः अनुमत्या इतरे जनाः आश्चर्यचकिताः, किन्तु गोपालमहोदयः सानन्दम् अस्मयत्। मासद्वयोत्तरं प्रशान्तः पद्मजा च एतयोः विवाहः भूतः। वरयात्रा प्रस्थिता। गोपालमहोदयः पद्मजायै आशीर्वचनं दत्तवान्। कल्याणमस्तु, तन्मे मनःशिवसङ्कल्पमस्तु। 1 वर्षं व्यतीतं। पद्मे, अयि पद्मे, सत्वरं बहिः आगच्छ। प्रशान्तः आगतवान्। पद्मायाः श्वश्रूः ताम् आहूतवती। पद्मा महानसात् बहिः आगतवती। प्रधानप्रकोष्ठे प्रशान्तः सर्वेभ्यः कौष्माण्डं दत्तवान्। बहुकालात् अनन्तरं तस्य वाणिज्यम् अभिवृद्धम्, अतः सः बहु अहृष्यत्। पितरौ प्रणम्य सः चलभाषे वार्तालापमग्नः भूतः। पद्मे, प्रशान्तस्य वाणिज्यम् अभिवृद्धम्, अद्य सः बहु आमोदितः। इदं यशः त्वया एव अर्जितम् इति पद्मायाः श्वश्रूः। सत्यमेव पद्मे, तव संयमः कारणीभूतः। न हि तात अयं मम भार्याधर्मः एव, किन्तु भवतौ प्रशान्तस्य जन्मदातारौ, अस्मिन् यशसि भवतोः अधिकारः। पद्मा सविनयम् अब्रवीत्। अस्तु, अद्य वयं रात्रिभोजनार्थं बहिः गच्छामः। आम्। अम्ब, श्वः 11:30 मम वयस्याः भोजनार्थम् आगमिष्यन्ति। मम यशः उत्सवीकर्तुं मया एव आहूतम्। पद्मे, श्वः स्वादिष्ठम् उत्तमञ्च भोजनं सिद्धीकुरु। सम्यक् स्मर, कोऽपि प्रमादः न स्यात्। सर्वं समीचीनं भवेत्। 10 वयस्याः सन्ति। अस्तु, इदानीं शीघ्रं भोजनं परिवेषय, बहु बुभुक्षामि इत्युक्त्वा प्रशान्तः अन्तर्कक्षे अगच्छत्। श्वश्रूः किञ्चित् आश्चर्यं कृतवती। पद्मा तु यथा नित्यं शान्ता एव आसीत्। सा सर्वेषां कृते भोजनं पर्यवेषयत्। अन्यद्युः पद्मा उषःकाले 4 जागरिता। प्रथमं तया अखिलं सदनं सम्मार्जितं। तदनन्तरं नूतनाः जवनिकाः, नूतनाः आच्छादकाः, पर्यङ्कपटः, नूतनः पादकटः, नूतना पुष्पाधानी, एतैः सा प्रधानप्रकोष्ठं सुशोभितवती। श्वशुरौ प्रशान्तः एतान् कषायपेयं दत्त्वा अवशिष्टानि कार्याणि कृतवती। किञ्चित् कालात् अनन्तरं स्नात्वा अघोरकष्टोद्धरणं स्तोत्रं सल्लपन्ती सा पक्तुम् आवश्यकानि वस्तूनि एकत्रीकृतवती। शनैः शनैः सा विविधान् खाद्यपदार्थान् अपचत्। गुडरोटिकाः, सूपं, पर्पटाः, ओदनः, अवलेहः, उपसेचनम्, आलूकशाकं, लवणयुक्ताः कर्कटिगोलकाः, पलाण्डुगोलकाः, विविधाः पदार्थाः। अधुना प्रशान्तः नूतनयुतकम् उरुकं च परिधाय सिद्धो जातः। पद्मा अपि नूतनां शाटिकां पर्यदधात्। किञ्चित् कालात् अनन्तरम् अतिथीनाम् आगमनं भूतम्। सर्वैः सुहृद्भिः शुभाशयाः दत्ताः। प्रशान्तः आनन्दितः। पद्मा सर्वेषां कृते मधुरम् आपानकम् आनयत्। सर्वे आपानकम् अस्वदन्तः। पद्मा रिक्तान् काचचषकान् स्थालिकायाम् आदधात्। स्थालिकां गृहीत्वा सा महानसं गच्छन्ती आसीत्। तदा एव श्वश्रा अनवधानेन आघातेन चषकभरिताः स्थालिकाः तस्याः हस्तात् न्यपतत्। पद्मे, किं करोषि? अन्धा असि वा? मया ह्यः एव उक्तं, कोऽपि प्रमादः न स्यात्। इदानीं झटिति मार्जय। प्रशान्तः सकोपम् अब्रवीत्। प्रशान्त, मा कुप्य। मम अनवधाना स्थालिका पतिता। आवा मार्जयावः। अम्ब, त्वम् उपविश, सा एव करोति। पद्मा प्रधानप्रकोष्ठे प्रसारितान् सूक्ष्मान् काचखण्डान् एकत्रीकृतवती। प्रकोष्ठं पुनरेकवारं सम्मार्जितवती। तदनन्तरं सा भोजनाय आसनानि स्थापितवती। भोजनस्थालिकाः तथा प्रत्येकस्याः स्थालिकाया वामतः जलचषकान् स्थापितवती। प्रत्येकां स्थालिकाम् अभितः सुन्दरां रङ्गवल्लीम् आरेखितवती।
खाद्यपदार्थेषु केचन खाद्यपदार्थान् पुनश्च उष्णीकृत्वा सा भोजनं परिवेशितवती। सर्वे जनाः सहनाववतु प्रार्थनां गीत्वा भोजनम् आरब्धवन्तः। प्रत्येकः पदार्थः रुचिपूर्णः आसीत्। तत् षड्रसयुक्तं स्वादिष्ठं भोजनम् आस्वाद्य अतिथयः समतुष्यन्। वहिनी, भवती अन्नपूर्णा अस्ति खलु? अरे प्रशान्त, भाग्यवान् असि त्वं। वहिनी, मम भार्याम् अपि पाककलां पाठयतु। पद्मा केवलम् अस्मयत्। अन्या सूपम् ऐच्छत्। तत् परिवेशयितुं पद्मा स्थालिकायाः समीपे आगच्छत्। तस्याः हस्ते उष्णं सूपपात्रम् आसीत्। तेन सह सा किञ्चित् अवेपत्। तदा एव सा सहसा अधस्तात् अभ्रशत्। पद्मे, किम् अभवत्? पद्मे, अयि पद्मे, पद्मे! सर्वे उदतिष्ठन्। पद्मजां शयनकक्षे नेतुं श्वशुरः प्रशान्तम् आदिशत्। किञ्चित् कुपितः प्रशान्तः तां शयनकक्षे अनयत्। पद्मायाः शरीरं तप्तं भूतं। प्रशान्तस्य एकः वयस्यः वैद्यम् आहूतवान्। वैद्यमहोदयः आगच्छत्। नाडीपरीक्षाम् अकरोत्। चिन्ता मास्तु, परिश्रमबाहुल्यात् सा श्रान्ता। किन्तु इदानीं सप्ताहोत्तरम् एव तया गृहकार्याणि करणीयानि। तावत्पर्यन्तं पर्याप्ता निद्रा, सौम्यं भोजनं, विश्रामः च एते अत्यावश्यकाः। न चेत् सा चिरदुर्बला भविष्यति, अशक्ता भविष्यति, वैद्यमहोदयः अवदत्। आम्, वयं तथैव कुर्मः। गते वैद्ये मार्तण्डमहोदयः गोपालमहोदयं चलभाषेन सम्पर्कम् अकरोत्। तं शान्ततया पद्मायाः विषये सः अकथयत्। गोपालमहोदयः अपि सत्वरं सभार्या ततः प्रातिष्ठत्। रात्रौ 12 पद्मा समाश्वसीत्। सा श्रान्ता एव आसीत्। श्वश्रुः तस्याः कृते मुद्ग ओदनं कृतवती। सा ओदनं खादित्वा वैद्यमहोदयेन दत्तं भेषजम् अखादत्। अम्ब, प्रशान्तः कुत्र अस्ति? मध्याह्ने सर्वेषां भोजनं भूतं वा? भवती भोजनं कृतवती वा? तात पद्मे, इदानीं शान्तं स्वपिः। श्वः वदावः। मत्कृते भवती एतावत्पर्यन्तं जागृता अस्ति। अम्ब, प्रशान्तः कुत्र? सः युवयोः कक्षे सुप्तवान्। प्रशान्तस्य पिताश्री अपि तत्र एव सुप्तवान्। अहम् अत्र स्वपिमि। त्वमपि शान्ततया स्वपिः। किन्तु अम्ब, श्वश्रुः तां सस्नेहं न्यद्रापयत्। स्वयं तु प्रशान्तविषये अचिन्तयत्। सः पद्मायै किञ्चित् कुपितः आसीत्। किमर्थं? पद्मा तस्य यशोत्सवं शून्यीकृतवती। प्रथमं चषकान् भेदितवती, तदनन्तरं भोजनसमये पतितवती। समाप्ते भोजने सः पयोहिमम् आनेतुम् ऐच्छत्। तदनन्तरं चित्रपटकार्यक्रमः निश्चितः तेन। किन्तु पद्मा अकस्मात् पतिता। प्रशान्तेन उत्सवं शून्यीकुर्वन्ती पद्मा दृष्टा। न तु स्वस्य कष्टकाले साहाय्यभूता निष्ठावती अर्धाङ्गिनी। हन्त। अन्यद्युः गोपालमहोदयः सभार्या निजदुहितुः श्वशुरगृहम् आगच्छत्। पद्मा कक्षे निद्रिस्ता आसीत्। तस्याः माता तां प्रपश्य किञ्चित् अरोदत्। सा तां सार्धवर्षोत्तरं पश्यन्ती आसीत्। महोदये, अलं चिन्तया। अधुना पद्मा निरामया अस्ति। केवलं विश्रामः आवश्यकः। साधु, तन्मे मनः शिवसङ्कल्पमस्तु। गोपालमहोदयः पुनश्च अलपत्। श्रीमन्, भवान् वारं वारम् इदं वाक्यं लपति। विवाहात् प्रभृति अहं प्रष्टुम् इच्छामि। सुसमये दुस्समये भवान् इदं वाक्यं लपति। किमर्थम्? मार्तण्डमहोदयः अपृच्छत्। पद्मां प्रति पश्यन् गोपालमहोदयः शान्ततया अकीर्तयत्। शुक्लयजुर्वेदे शिवसङ्कल्पसूक्तं नाम एकं सूक्तं वर्तते। यस्मिन् सूक्ते ऋषिभिः मनसः सामर्थ्यं वर्णितं। मनः इति प्रधान इन्द्रियमस्ति। 10 इन्द्रियाणि भावनाः मनसः अधीनाः। इदं मनः चपलतमं जविष्ठं च अस्ति। कोऽपि कुशलः सारथी स्वस्य रथं कौशल्येन चालयित्वा
रथारूढं मनुष्यं निर्दिष्टे स्थाने सुरक्षितं नयति तद्वत् सुसारथी मनः ज्ञानेन्द्रियरूप अश्वान् चालयित्वा शरीररथे आरूढं मनुष्यम् उचितं स्थानं प्रापयति, शुभं करोति। मनसा कृतः सङ्कल्पः शिवः अस्ति चेत् दुस्समयः अपि सुसह्यः भवति। मनुष्यः अनुशयपरम्परायाम् अपि सकारात्मकः भवति। पद्मा एनमेव उपदेशं पालितवती। मम आशीर्वचनात् इदमेव पठितवती। प्रशान्तमहोदयः तु इदं सर्वं विस्मृतवान्। अनेन ज्वरेण एव सा बाधिता, न तु शारीरिकज्वरेण। गोपालमहोदयः साश्रु अब्रवीत्। सत्यमेव, प्रशान्तस्य अर्धाङ्गिनी तस्य शिवं शुभं च चिन्तितवती, परन्तु व्यर्थम्। स्वस्य श्वशुरपित्रोः वार्तालापम् आकर्ण्य बहिः स्थितः प्रशान्तः पश्चात्तापदग्धः अभवत्। पद्मायाः वाक्यं तेन स्मृतम्, उन्नति अथवा अवनति न केवलं वाणिज्ये अपि तु जीवने अपि विद्यते। तत्र मनसः सन्तुलनं कुर्मः चेत् शुभमेव भवति। सः सत्वरम् एव अन्ते गत्वा तयोः क्षमां याचितवान्। गोपालमहोदयः किञ्चित् अस्मयत्। प्रदोषकाले पद्मायाः ज्वरः शून्यीभूतः। प्रथमं प्रशान्तः कक्षे अगच्छत्। पद्मे, क्षमस्व माम्, अहम् अपराधी अस्मि। तव अनुरागः नैव अवगतः मया। मत्प्रमादात् एव त्वम् आमयग्रस्ता। मम गर्वहरणं भूतं। त्वं यत्किमपि शासनं करोषि तत् अहं सहे, किन्तु कृपया मां क्षमस्व। शासनं तु भवति एव, पद्मा सस्मितम् अवदत्। शासनम् इदमेव, यदा अहं सशक्ता भवामि तदा वयं सर्वे बहिः भोजनार्थं गच्छामः। अहम् अक्कामपि अत्र आह्वयामि। निश्चयेन वयं सर्वे गच्छामः, किन्तु तव कोपः शान्तः भूतः वा? आम्, इदानीं किञ्चित् कुप्यामि। एषः कोपः शनैः शनैः शान्तः भविष्यति। पद्मे, पद्मे, त्वं कियति? न किमपि वदतु प्रशान्त। अहं भवतः अर्धाङ्गिनी, भवान् मम हृदयनाथः। वैवाहिकजीवने दाम्पत्यकलहः वर्तते एव, तत्र चिरकोपः हानिकारकः। भवता स्वप्रमादः अवगतः, मम कोपः अपि शान्तः भविष्यति। आवां पुनश्च शिवसङ्कल्पं कुर्वः। वैवाहिकजीवनं सुखेनैव जीवामः। बाढं पद्मे, सत्यमेव शिवसङ्कल्पमस्तु।